कि लगी तकानी धन्यास्तु ये भारत भूमि भागे स्वर्गापवर्ग स्पदे हेतु भूते भवन्ति भूया पुरुषा सुरत्वात्। अद्य दिने अत्र उपस्थितायां सर्वेभ्यः अभिवादनं करोमि। अद्य अहम् अस्माकं देवभाषा समृद्ध भाषा उत्तमं भाषा महान् भाषा संस्कृत भाषायां भारतस्य विषये भारतस्य नामस्य उपरि निर्माणं भवति। प्रथमं यः कदापि भ्रातुः अधिकारं न ऋतवान् सः रामस्य भ्राता भरतः। द्वितीयः दुष्टस्य कुन्तलायां पुत्रे बाल्यावस्थाये मृगेन्द्रस्य दन्ताः क्रीडया गणनीकृता ते भरतः। तृतीयः पूर्णत्यागमूर्तिः तथापि च भावुकः एतादृश दृढभरतः। अस्माकं वैदिकराष्ट्रगीते भारतस्य संस्कृति सभ्यतां चरित्रं दर्शयति। अस्माकम् आचार्याः प्रशंसयति यत् ओम आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायत अस्मिन् राष्ट्रे राजन्य ऐश्वर्यः सुरो महारथो जायत दोग्धी धेनो वोढानवानासु शक्तिः पुरन्ति योषा जिष्णुर्देष्टाः सभेयो युवयस्य यजमानस्य वीरो जायत निकामे न पर्जन्यो वर्षतु फलिन्यो न औषधे भञ्जन्तं योगक्षेमो न कल्प्यतं समानी वाकृतिः समाना हृदयानिवः समानमस्तु मनः तथा वा सुशास्यति। सर्वेत्र सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कञ्चित् दुःखमाप्नुयात्। ओम शान्तिः शान्तिः शान्तिः। भारतः विश्वस्य एकमेव राष्ट्रः यस्मिन् मरुभूमौ विश्वस्य पवित्रतमः मातृस्वरूपः धर्मग्रन्थ श्रीमद्भगवद्गीता निर्मिता अस्ति। अस्मिन् देशे देशभक्तवीरश्रावकः जननायक श्रद्धावल्लभः नेताजी सुभाष चंद्र बोस मृत्युंजय चंद्रशेखर आजाद वीर भगत सिंह सत्यनिष्ठ महात्मा गांधीनः केसरी तिलकः अस्मिन् पवित्रदिने अस्माकं देशस्य कृते बलिदानं कृतवन्तः सर्वेभ्यः महावीराः शहीदेभ्यः नमस्करोमि। अन्ते आर्यावर्तस्य हृदयसम्राटः मर्यादा पुरुषोत्तमः श्रीरामस्य वचनं उक्त्वा अपि स्वर्णमयी लङ्का मे रोचते लक्ष्मण जननी जन्मभूमिश्च स्वर्गादपि गरीयसी।